नमस्कारः। अहं सम्भाजिः पाटिलः संस्कृतभारत्याः विदर्भप्रान्तस्य मन्त्री इति उत्तरदायित्वं निर्वहामि। संस्कृतस्य प्रसारार्थं नैजं सर्वं ददाम्यहं, संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् इति ध्येयं स्वीकृत्य वयं सर्वेपि संस्कृतभारत्याः कार्यकर्तारः कार्यं कुर्मः। 10 दिनात्मकं संस्कृतसम्भाषणशिबिरं, बालकेन्द्रं, गीताकेन्द्रं, पत्राचारद्वारा संस्कृतम् इति बहून् उपक्रमान् वयं सञ्चालयामः। नागपुरमहानगरे चिट्नवीस् सेण्टर् इति विख्याता संस्था अस्ति। एषा संस्था विविधानां कार्यक्रमाणां प्रोत्साहनं करोति। एतस्याः संस्थायाः सहकार्येण वयं संस्कृतकट्टा इति अभिनव उपक्रमस्य अत्र आयोजनं कृतवन्तः। अत्र सर्वेपि संस्कृतप्रेमिणः आगत्य स्वस्य प्रस्तुतिं कुर्वन्ति। तत्र कथाः, गीतानि, नाट्यं, सम्भाषणं, पाकविधिः, प्रवासवर्णनम् एतत् सर्वम् अत्र अन्तर्भवति। प्रत्येकमासस्य प्रथमे तथा तृतीये रविवासरे सायङ्काले 4:00 5:00पर्यन्तम् एतस्य उपक्रमस्य आयोजनं भवति। अहं सर्वान् संस्कृतप्रेमिणः प्रार्थनां करोमि यत् कृपया अस्य उपक्रमस्य भवन्तः सर्वे सहभागं स्वीकुर्वन्तु। तदर्थम् अस्माकं कार्यक्रमसंयोजिका अस्ति योगिता भगिनी। तस्याः क्रमाङ्कं वदामि: 9423033340। योगिता भगिनी एतस्य कार्यक्रमस्य संयोजिका अस्ति। भवन्तः सर्वे सम्पर्कं कुर्वन्तु, आगच्छन्तु। स्वागतम्।